ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनमे वशमानय स्वाहा। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैकरूपिण्ये नमः। ॐ नमः शिवाय। ॐ श्रीगुरुभ्यो नमः। वगलचर्लवेणुगोपालदत्तात्रेय नमः। ॐ नमः शिवाय। आत्मेश्वर पंचरत्न स्तोत्रम षडाधारोर्ध्वसन्निष्ठम् षडाधारोर्ध्वसन्निष्ठम् षडुत्कर्षस्थलेश्वरम् षट्सभारमणं वन्दे षडद्वाराधनं क्षमम् षडाधारोर्ध्वसन्निष्ठम् षडुत्कर्षस्थलेश्वरं षट्सभारमणं वन्दे षडद्वाराधनक्षमम् श्रीमत्श्रीकुन्दमूलस्थललसितमहायोगपीठे निषण्णः सर्वाधारो महात्म्याप्यनुपमित महास्वादिकैलासवासी यस्यास्ते कामिनीया नतजनवरदा योगमाता महेशी सोऽव्यादात्मेश्वरो मां शिवपुररमणः सच्चिदानन्दमूर्तिः यो वेदान्तविचिन्त्यरूपमहिमायं याति सर्वं जगत् येनेदं भुवनं भृतं विधिमुखा कुर्वन्ति यस्मै नमः। यस्मात् सम्प्रभवन्ति भूतनिकरा यस्य स्मृतिर्मोक्षकृत् यस्मिन् योगरतिः शिवेति स महानात्मेश्वरः पातु नः। तुर्यातीत पदोद्वगं गुणपरं सत्तामयं सर्वगं संवेद्यं श्रुतिशीर्षगैरनुपमं सर्वाधिकं शाश्वतम् ओङ्कारान्तरबिन्दुमध्यसदनं ह्रीङ्कारलभ्यं गुणुमोमो व्योमाकार शिखाविभावि मुनिसन्दृश्यं चिदात्मेश्वरं वेदान्तार्धविचक्षणैरचितरां ब्रह्मेति यः कथ्यते अप्यन्यैर्योगिजनैर्महापुरुष इत्यष्टाहिंदिविश्चिन्तितः कैश्चिल्लोकविपत्तिकृत् त्रिनयनः श्रीनीलकण्ठस्मृतः तं वन्दे परमात्मनाथमनिशं कुन्दद्रुमाधस्थितम्। ओ आत्मे स्मरस्तुते सम्पूर्णम्। ॐ शिव आपद्विमोचनस्तोत्रम् अद्य करिष्ये नमः। श्रीमत्कैरातवेदोद्भटरुचिरतनो भक्तरक्षात्तदेक्ष प्रोच्छं तारादितृप्तद्विपनिकर समुत्सारहर्यक्षवर्य तत्पादैकाश्रयोऽहं निरुपमकरुणावारिधे भूरितप्त त्वामद्वैकाग्रभक्त्या गिरिशसुत विभो सौमि देव प्रसीद। पार्धः प्रत्यदिवर्गप्रशमनविधये दिव्यमुग्रं महास्त्रं लिप्सुध्रियाय महेशं व्यतनुत विविधानीष्टसिद्ध्यै तपांसि दिक्षुः कामानमुष्मै शबरवपुरभूत् प्रीयमाणः पिनाकी तत्पुत्रात्मा अविरासीस्तदनु च भगवन् विश्वसंरक्षणाय घोरारण्ये हिमाद्रौ विहरसि मृगया तत्परश्चापधारी देवश्रीकण्ठसूनो विशिखविकिरणै
श्यापदानासु निघ्नन् एवं भक्तान्तरङ्गेष्वपि विविधभयोद्भ्रान्तचेतो विकारान् धीरस्मीरार्ध भीषानिकरविसरणैश्चापि कारुण्यसिन्धो विक्रान्तैरुग्रभावैः प्रतिभटनिवहैः सन्निरुद्धं समन्ताम् आक्रान्ता क्षत्रमुख्या शबरसुतभवद्ध्यानमग्नान्तरङ्गाः लब्ध्वा तेजस्त्रिलोकी विजयपटुसस्तारिवंशप्ररोहान् दग्ध्वा सम्पूर्णकामाः प्रदिशतु स भवान् मक्रमापद्विमोक्षम्। ॐ शिवापद्विमोचनस्तोत्रं सम्पूर्णं। लोकाः समस्ताः सुखिनो भवन्तु, लोकाः समस्ताः सुखिनो भवन्तु, लोकाः समस्ताः सुखिनो भवन्तु। ॐ शान्तिः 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 स्वस्ति।